अथाष्टपञ्चाशः सर्गः। ततस्त्रिशङ्कोर्वचनम् श्रुत्वा क्रोधसमन्वितम् ऋषिपुत्रशतम् राम राजानमिदमब्रवीत्। प्रत्याख्यातोऽसि दुर्मेधो गुरुणा सत्यवादिना, तम् कथम् समतिक्रम्य शाखान्तरमुपेयिवान्। इक्ष्वाकूणाम् हि सर्वेषाम् पुरोधाः परमागतिः, न चातिक्रमितुम् शक्यम् वचनम् सत्यवादिनः। अशक्यमिति सोवाच वसिष्ठो भगवान् ऋषिः, तम् वयम् वै समाहर्तुम् कर्तुम् शक्ताः कथञ्चन। बालिशस्त्वम् नरश्रेष्ठ गम्यताम् स्वपुरम् पुनः, याजने भगवान् शक्तस्त्रैलोक्यस्यापि पार्थिव। अवमानम् कथम् कर्तुम् तस्य शक्ष्यामहे वयम्। तेषाम् तद्वचनम् श्रुत्वा क्रोधपर्याकुलाक्षरम् स राजा पुनरेवैतानिदम् वचनमब्रवीत्। प्रत्याख्यातो भगवता गुरुपुत्रैस्तथैव हि, अन्याम् गतिम् गमिष्यामि स्वस्ति वोऽस्तु तपोधनाः। ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यम् घोराभिसंहितम्, शेपुः परमसङ्क्रुद्धाश्चण्डालत्वम् गमिष्यसि इत्युक्त्वा ते महात्मानो विविशुस्वम् स्वमाश्रमम्। अथ रात्र्याम् व्यतीतायाम् राजा चण्डालताम् गतः, नीलवस्त्रधरो नीलः पुरुषोध्वस्तमूर्धजः, चित्यमाल्याङ्गरागश्च आयसाभरणोऽभवत्। तम् दृष्ट्वा मन्त्रिणः सर्वे त्यज्य चण्डालरूपिणम्, प्राद्रवन् सहिता रामपौरायेऽस्यानुगामिनः। एको हि राजा काकुत्स्थ जगाम परमात्मवान्, दह्यमानो दिवारात्रम् विश्वामित्रम् तपोधनम्। चण्डालरूपिणम् राममुनिः कारुण्यमागतः, कारुण्यात् स महातेजा वाक्यम् परमधार्मिकः। इदम् जगाद भद्रम् ते राजानम् घोरदर्शनम्, किमागमनकार्यम् ते राजपुत्रमहाबला। अयोध्याधिपते वीरशापाच्चण्डालताम् गतः, अथ तद्वाक्यमाकर्ण्य राजा चण्डालताम् गतः। अब्रवीत् प्राञ्जलिर्वाक्यम् वाक्यज्ञो वाक्यकोविदम्, प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च। अनवाप्यैव तम् कामम् मया प्राप्तो विपर्ययः, सशरीरो दिवम् यायामिति मे सौम्यदर्शन। मया चेष्टम् क्रतुशतम् तच्च नावाप्यते फलम्, अनृतम् नोक्तपूर्वम् मे न च वक्ष्ये कदाचन। कृच्छ्रेष्वपि गतः सौम्यक्षत्रधर्मेण ते शपे, यज्ञैर्बहुविधैरिष्टम् प्रजाधर्मेण पालिताः। गुरवश्च महात्मानः शीलवृत्तेन तोषिताः, धर्मे प्रयतमानस्य यज्ञम् चाहर्तुमिच्छतः। परितोषन्न गच्छन्ति गुरवो मुनिपुङ्गवा, दैवमेव परम् मन्ये पौरुषम् तु निरर्थकम्। दैवेनाक्रम्यते सर्वम् दैवम् हि परमागतिः, तस्य मे परमार्थस्य प्रसादमभिकाङ्क्षतः। कर्तुमर्हसि भद्रम् ते दैवोपहतकर्मणः, नान्याम् गतिम् गमिष्यामि नान्यच्छरणमस्ति मे। दैवम् पुरुषकारेण निवर्तयितुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 58 सर्गः।